श्रीगोदास्तुतिः। श्रीमान् वेङ्कटनाथार्य कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। श्रीविष्णुचित्तकुलनन्दनकल्पवल्लीं श्रीरङ्गराजहरिचन्दनयोगदृश्यां साक्षात् क्षमां करुणया कमलामिवाण्यां गोदामनन्यशरणं प्रपद्ये। श्रीविष्णुचित्तकुलनन्दनकल्पवल्लीं श्रीरङ्गराजहरिचन्दनयोगदृश्यां साक्षात् क्षमां करुणया कमलामिवाण्यां गोदामनन्यशरणं प्रपद्ये। वैदेशिकश्रुतिगिरामपि भूयसीनां वर्णेषु मातिमहिमा नहि मादृशां ते इत्थं विदन्तमपि मां सहसैव गोदे मौनद्रुहो मुखरयन्ति गुणास्त्वदीयाः। त्वत्प्रेयसश्रवणयोरमृतायमानां तुल्यां त्वदीयमणिनूपुरसिञ्चितानां गोदे त्वमेव जननी त्वदभीष्टवार्हां वाचं प्रसन्नमधुरां मम संविधेहि। कृष्णान्वयेन ददतीं यमुनानुभावं तीर्थैर्यथा वदवगाह्य सरस्वतीं ते गोदे विकस्वरधियां भवती कटाक्षात् वाचस्फुरन्ति मकरन्दमुचकवीनाम्। अस्मादृशामपकृतौ चिरदीक्षितानाम् अह्नाय देवि दयते यदसौ मुकुन्दः तन्निश्चितं नियमितस्तव मौलिदाम्ना तन्त्रीनिनादमधुरैश्च गिरां निकुम्भैः। शोणाधरेऽपि कुचयोरपि तुङ्गभद्रा वाचां प्रवाहनिवहेऽपि सरस्वती त्वम् अप्राकृतैरपि रसैर्विरजा स्वभावात् गोदापि देवि कमितुर्ननु नर्मदासि। वल्मीकतश्रवणतो वसुधात्मनस्ते जातो बभूव स मुनिः कविसार्वभौमः गोदे किमद्भुतमिदं यदमी स्वदन्ते वक्त्रारविन्दमकरन्दनिभा प्रबन्धाः। भोक्तुं तव प्रियतमं भवतीव गोदे भक्तिं निजां प्रणयभावनया गृह्णन्तः उच्चावचैर्विरहसङ्गमजैरुदन्तैः शृङ्कारयन्ति हृदयं गुरवस्त्वदीयाः। मातः समुदितवतीमधिविष्णुचित्तं विश्वोपजीव्यममृतं वचसा दुहानां तापच्छदं हिमरुचेरिव मूर्तिमण्यां सन्तप्पयोदिदुहितुः सहजां विदुस्त्वाम्। तातस्तु ते मधुभिदस्तुतिलेशवश्यात् कर्णामृतैस्तुतिशतैरणवाप्तपूर्वं त्वन्मौलिगन्धसुभगा मुपहृत्य मालां लेभे महत्तरपदानुगुणं प्रसादम्। दिग्दक्षिणापि परिपक्त्रिमपुण्यलभ्यात्
सर्वोत्तरा भवति देवि तवावतारात् यत्रैव रङ्गपतिना बहुमानपूर्वं निद्रालुनापि नियतं निहिताः कटाक्षाः प्रायेण देवि भवती व्यपदेशयोगात् गोदावरी जगदिदं पयसा पुनीते यस्यां समेत्य समयेषु चिरं निवासात् भागीरथी प्रभृतयोऽपि भवन्ति पुण्याः नागेशयः सुतनुपक्षिरथः कथं ते जातः स्वयं वरपतिः पुरुषः पुराणः एवं विधा समुचितं प्रणयं भवत्याः सन्दर्शयन्ति परिहासगिरः सखीनाम् त्वद्भुक्तमाल्यसुरभीकृतचारुमौलेः हित्वा भुजान्तरगतामपि वैजयन्तीं पत्युस्तवेश्वरीमिथ प्रतिघातलोलाः बर्हातपत्ररुचिमा रचयन्ति भृङ्गाः आमोदवत्यपि सदा हृदयङ्गमापि रागान्वितापि ललितापि गुणोत्तरापि मौलिस्रजा तव मुकुन्द किरीटभाजा गोदे भवत्यधरिता खलु वैजयन्ती त्वन्मौलिदामणि विभोः शिरसा गृहीते स्वच्छन्दकल्पितसपीतिरसप्रमोदाः मञ्जुस्वना मधुलिहो विदधुः स्वयं ते स्वायंवरं कमपि मङ्गलतूर्यघोषम् विश्वासमानरजसा कमलेन नाभौ वक्षस्थले च कमलास्तनचन्दनेन आमोदितोऽपि निगमैर्विभुरङ्घ्रियुग्मे धत्तेन तेन शिरसा तव मौलिमालाम् चूडापदेन परिगृह्य तवोत्तरीयं मालामपि त्वदलकैरधिवास्य दत्तां प्रायेण रङ्गपतिरेष बिभर्ति गोदे सौभाग्यसम्पदभिषेकमहाधिकारम् तुङ्गैरकृत्रिमागिरः स्वयमुक्तमाङ्गैः यं सर्वगन्ध इति सादरमुद्वहन्ति आमोदमन्यमधिगच्छति मालिकाभिः सोऽपि त्वदीयकुटिलालकवासिताभिः धन्ये समस्तजगतां पितुरुत्तमाङ्गे त्वन्मौलिमाल्यभरसम्भरणेन भूयः इन्दीवरस्रजमिवा ददति त्वदीयान् आकेकराणि बहुमानविलोकितानि रङ्गेश्वरस्य तव च प्रणयानुबन्धात् अन्योन्यमाल्यपरिवृत्तिमभिष्ठुवन्तः वाचालयन्ति वसुधेरसिकास्त्रिलोकीं न्यूनाधिकत्वसमता विषयैर्विवादैः दूर्वादलप्रतिमया तव देहकान्त्या गोरोचनारुचिरया च रुचेन्दिरायाः आसीदनुञ्झितशिखावलकण्ठशोभं माङ्गल्यदं प्रणमतां मधुवैरिगात्रम्
अर्च्यं समर्च्य नियमैर्निगमप्रसूनैः नाथं त्वया कमलया च समेयिवांसं मातश्चिरं निरविशन्निजमाधिराज्यं मान्यामनुप्रभृतयोऽपि महीक्षितस्ते आर्द्रापराधिनि जनेभ्यभिरक्षणार्थं रङ्गेश्वरस्य रमया विनिवेद्यमाने पार्श्वे परत्र भवति यदि तत्र नासीत् प्रायेण देवि वदनं परिवर्तितं स्यात् गोदे गुणैरपणयन् प्रणतापराधान् भ्रूक्षेपयेव तव भोगरसानुकूलः कर्मानुबन्धि फलदानरतस्य भर्तुः स्वातन्त्र्यदुर्व्यसनमर्मभिदा निदानम् रङ्गे तटिद्गुणवतो रमयैव गोदे कृष्णाम्बुदस्य घटितां कृपया सुवृष्ट्या दौर्गत्यदुर्विषविनाशसुधानदीं त्वां सन्तः प्रपद्य शमयन्त्यचिरेण तापान् जातापराधमपि मामनुकम्प्य गोदे गोप्त्री यदि त्वमसि युक्तमिदं भवत्याः वात्सल्यनिर्भरतया जननी कुमारं स्तन्येन वर्धयति दष्टपयोधरापि शतमखमणिनीलाचारुकल्हारहस्ता स्तनभरणमिताङ्गी सान्द्रवात्सल्यसिन्धुः अलकविनिहिताभिः स्रग्भरा कृष्टनाथा विलसतु हृदि गोदा विष्णुचित्तात्मजानः शतमखमणिनीलाचारुकल्हारहस्ता स्तनभरणमिताङ्गी सान्द्रवात्सल्यसिन्धुः अलकविनिहिताभिः स्रग्भरा कृष्टनाथा विलसतु हृदि गोदा विष्णुचित्तात्मजानः इति विकसितभक्तेरुत्थतां वेङ्कटेशात् बहुगुणरमणीयां भक्तिगोदास्तुतिं यः स भवति बहुमान्यः श्रीमतो रङ्गभर्तुः चरणकमलसेवां शाश्वतीमभ्युपैष्यन् इति विकसितभक्तेरुत्थतां वेङ्कटेशात् बहुगुणरमणीयां भक्तिगोदास्तुतिं यः स भवति बहुमान्यः श्रीमतो रङ्गभर्तुः चरणकमलसेवां शाश्वतीमभ्युपैष्यन् श्रीमान् वेङ्कटनाथार्य कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृति इति श्रीवेदान्तदेशिकविरचित गोतास्तुति सम्पूर्णम्।